अमगिञ्जनानां प्रथमं पात्रमकृतिमं दयायाः स्तुवन्ति ये स्तुतिभिरमुभिरन्वहं त्रयीमयीं त्रिभुवनमातरं नमः गुणाधिका गुरुदरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः भवन्ति ते भुवि बुधभाविताशयाः त्वं वेष्णवेश किरणन्तवीर्या विश्वस्य बीजं परिमासि माया सम्मोहितं देवि समास्तमेता त्वं वै प्रसन्ना भुवि मोक्षहेतो विद्या समस्तास्तव देवि वेदा स्त्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयेत का ते स्तुतिस्ताभ्य परा परोऽपि रक्षांसि अत्र प्रविशाश्च नारा यत्रारयोगस्य बलानि।